शैलेशदयापात्रुन्धिभक्त्यादिगुणार्णवं यतीन्द्रप्रणं वन्दे रम्बिजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहरस्तरितराणितनाय मेने स्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। ॐ अशेष चिरचिद्वस्तुशेषणे शेषशायिने निर्मलानन्दकल्याणनिधये विष्णवे नमः। परं ब्रह्मैवाज्ञं भ्रमपरिगतं संसरितत्परोपाध्यारूढं विवशोऽशुभस्यास्पदमिति श्रुतिन्यायावेदं जगद्विदं मोहनमिदं तमोजयनापास्तं स हि विजयते यामुनमुनिः। श्रीमत् वेदार्थ संग्रह கரகம் இது கை கொடுத்து அனுப்பிக்கலாம். வேதார்த்த சங்கிரக அவளுக்கு புண்ணியாவாச்சனம் பண்ணணும்னு சொல்லும். என்னன்னாக்கா ஸ்தானாச்சாரிய நிர்தேசம் கொடுத்தாரு. वेदार्थ संग्रहे क्रमप्राप्तः नारायणस्य परत्वसिद्धि प्रतिपादन प्रकार घट्टः। यद्यपि श्रुत्या नारायणपरत्वं प्रतिपादितं तन्नारायणपरत्वमेव उपबृंहणभूतम् इतिहासपुराणादिकमपि प्रतिपादयति इति तु स्पष्टं प्रतिपत्तव्यं स्पष्टं प्रतिपादनीयं च इति दृष्ट्या इतिहासपुराणप्रमाणादिकम् उपादाय श्रुत्युक्तं तं नारायणपरत्वं कथम् उपबृंहितम् इति इदानीम् अस्मिन् प्रघट्टे समुपदर्शयति। तदादौ तद्ग्रन्थभागस्य पारायणम् इतिहासपुराणेषु च सृष्टिप्रलयप्रकरणयोः इदमेव परतत्त्वमित्यवगम्यते। यथा महाभारते केन सृष्टमिदं सर्वं जगत्स्थावरजङ्गमं प्रलये च कमभ्येति तन्नो ब्रूहि पितामह इति पृष्टः। नारायणो जगन्मूर्तिरनन्तात्मा सनातनः इत्यादि च वदन् ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगत् नारायणोद्भवम् इति च प्राच्योदीच्य दाक्षिणात्य पाश्चात्य सर्वशिष्टैः सर्वधर्म सर्वतत्त्वव्यवस्थायाम् इदमेव पर्याप्तमित्यभिगीतपरिगृहीतं वैष्णवं च पुराणम्। जन्माद्यस्य यतः इति जगज्जन्मादिकारणं ब्रह्मैवेत्यवगम्यते तज्जन्मादिकारणं किमिति प्रश्नपूर्वकं विष्णोः सकाशादुद्भूतमित्यादिना ब्रह्मस्वरूपविशेषप्रतिपादनैकपरतया प्रवृत्तमिति सर्वसम्मतम्। तथा तत्रैव मयाख्याता व्यक्ताव्यक्तस्वरूपिणी पुरुषश्चाप्युभावेतौ लीयेते परमात्मनि। परमात्मा च सर्वेषामाधारः परमेश्वरः विष्णुनामा स वेदेषु वेदान्तेषु च गीयते। सर्ववेदवेदान्तेषु सर्वैः शब्दैः परमकारणतया अयमेव गीयतेत्यर्थः। यथा सर्वासु श्रुतिषु केवलपरब्रह्मस्वरूपविशेषप्रतिपादनायैव प्रवृत्तो नारायण अनुवाकः तथेदं वैष्णवं च पुराणम् सोऽहमिच्छामि धर्मज्ञ श्रोतुं त्वत्तो यथा जगत् बभूव भूयश्च यथा महाभाग भविष्यति। यन्मयं च जगद्ब्रह्मन् यतश्च तच्चराचरं लीनमासीद् यथा यत्र लयमेष्यति यत्र च इति
परब्रह्म किमिति प्रक्रम्य विष्णोः सकाशादुद्भूतं जगत्तत्रैव च स्थितं स्थितिसंयमकर्तारौ जगतोऽस्य जगच्च सः परः पराणां परमः परमा परमात्मा आत्मसंस्थितः रूपवर्णादिनिर्देशविशेषणविवर्जितः अपक्षयविनाशाभ्यां परिणामार्थिजन्मभिः वर्जितः शक्यते वक्तुं यः सदास्तीति केवलम्। सर्वत्रासौ समस्तं च वसत्यत्रेति वै यतः ततः स वासुदेवेति विद्वद्भिः परिपठ्यते। तद्ब्रह्म परमं नित्यम् अजमक्षयमव्ययम् एकस्वरूपं च सदा हेयाभावाच्च निर्मलम्। तदेव सर्वमेवैतद्व्यक्ताव्यक्तस्वरूपवत् तथा पुरुषरूपेण कालरूपेण च स्थितम्। स सर्वभूतप्रकृतिं विकारान् गुणादिदोषांश्च मुने व्यतीतः अतोत सर्वावरणोऽखिलात्मा तेनास्त्रितं यद्भुवनान्तराले समस्तकल्याणगुणात्मकोऽसौ स्वशक्तिलेशोद्धृतभूतवर्गः इच्छागृहीताभिमतो रुदेहः संसाधिताशेषजगद्धितोऽसौ तेजोबलैश्वर्यमहावबोधसुवीर्यशक्त्यादिगुणैकराशिः परः पराणां सकलानयत्र क्लेशादयः सन्ति परावरेशे। स ईश्वरो व्यष्टिसमष्टिरूपो व्यक्तस्वरूपः प्रकटस्वरूपः सर्वेश्वरः सर्वदृक् सर्ववेत्ता समस्तशक्तिः परमेश्वराख्यः। संज्ञायते येन तदस्तदोषं शुद्धं परं निर्मलमेकरूपं सन्दृश्यते वाप्यधिगम्यते वा तज्ज्ञानमज्ञानमतोऽन्यदुक्तम् इति परब्रह्मस्वरूपविशेषनिर्णयायैव प्रवृत्तम्। अन्यानि सर्वाणि पुराणानि अन्यपराण्येतदविरोधेन नेयानि अन्यपरत्वञ्च तत्तदारम्भप्रकारैरेव अवगम्यते। सर्वात्मना विरुद्धांशः तामसत्वादनादरणीयः। भगवद्रामानुजार्याः श्रीमन्नारायणस्य परत्वप्रतिपादनविषये विद्यमान इतिहासपुराणादिवचनादिकं निखिलमपि उपादाय सारभूतं वाक्यञ्च तस्मात् उद्धृत्य तद् अस्मत् पुरतः समुपस्थाप्य तत्रैव श्रुति इतिहासपुराणादिषु अन्यदेवता पारमार्थ्यादिकमपि कदाचित् उपपादितं तत्सर्वमपि नारायण परत्व अविरुद्धरूपेण इव ग्राह्यम्। यदि सर्वथा तद् विरोधादिकं परिदृश्यते तर्हि तत् अनादरणीयम्। यद्यपि श्रुति इतिहासपुराणादयः विशेषतः इतिहासपुराणादि उपबृंहण ग्रन्थाः अनादरयोग्याः न भवन्त्येव, तथापि इतिहासपुराणादीनाम् उत्पत्तिक्रमादिकं निखिलमपि आलोक्य तत्र राजस
तामस सात्विक रूपेण भेदमपि प्रकल्प्य राजस तामस सात्विक भेदस्तु कथमपि श्रुतिवाक्येषु न भवितुमेव अर्हति। अतः तत्र एकमपि वाक्यम् अनादरयोग्यं तु न भवत्येव। अविरुद्धरूपेण व्याख्यानादिकरणेन प्रतिपादनादिकरणेन अन्यान्यवाक्यसंयोजनेन स च अर्थः स्फुटो भवति। अत्रापि तादृशः प्रयासः कार्यः। यदि कदाचित् तथापि तेषां वाक्यानाम् एवं रूपेण परत्वशङ्कायां विप्रतिपत्त्यादिकम् उत्पादयति तदानीम् एतेषाम् इतिहासपुराणादीनाम् उत्पत्तिक्रमम् आलोक्य तत्र राजसतामस सात्विक भेदं प्रकल्प्य सात्विक पुराणानि निखिलानि अस्माभिः आदरणीयानि, राजस तामसयोः सात्विक अविरुद्धमेव निखिलम् अस्माभिः ग्राह्यम्, अन्यत् सर्वं तु त्याज्यम् इत्येवं रूपेण विवेकञ्च अस्मत्कृते अनुगृह्य नारायण परत्व प्रतिपादन वाक्यादिकं यद्वर्तते तेन सह श्रुतिवाक्यस्य समन्वयञ्च अर्थानुसन्धान प्रकारञ्च अस्मत्कृते अनुगृह्णन्ति भगवत्पादाः भाष्यकाराः भगवद्रामानुजाचार्याः। तदत्र इतिहासपुराणेषु सृष्टिप्रलययो प्रकरणयोः इदमेव परतत्त्वम् इत्यवगम्यते। इतिहासवाक्यं पुराणवाक्यादिकमपि वयम् आलोकयामः चेत् तत्रापि विशेषतः श्रुतौ इतिहासे पुराणे च सृष्टिप्रकरणं प्रलयप्रकरणं यदागच्छति तत्र सर्वत्रापि परतत्त्वं नारायणः एव इत्यवगम्यते। नाम नारायणस्य परतत्त्व प्रतिपादन प्रकारेणैव इदम् उपपादयति। यथा महाभारते इति महाभारतवचनं प्रथमम् इतिहासवाक्यं, तत्र प्रश्नः अपि आयाति, केन सृष्टमिदं सर्वं जगत् स्थावरजङ्गमं, स्थावरजङ्गमात्मकं च इदं जगत् केन सृष्टम् इत्येवं रूपेण प्रश्नकरणे सृष्टिस्तु अभूत्, लयसमये च कम् अभ्येति, कं प्राप्नोति इति च प्रश्नः आगतः। तदानीं पितामहः तं प्रश्नकर्तारं ब्रूते, नारायणो जगन्मूर्तिः अनन्तात्मा सनातनः। यः सनातनः नारायणः जगन्मूर्तिः नाम विश्वस्वरूपः, स एव अस्य जगतः सृष्टिस्थितिलयकर्ता। तं जगन्मूर्तिः इति विश्वरूपस्वरूपेणापि उपपादयति। तेन स एव जगद्रूपेण एवं रूपेण विस्तृतः। अतः वयं सर्वेपि इदं जगदेव तदीयं शरीरं, स एव एवं रूपेण अवस्थितः, सः नारायणः एव एवं रूपेण अवस्थितः। अतः तदीयं विश्वरूपत्वं प्रतिपादयन् तस्यैव नारायणस्य उपादानकारणत्वम् एवञ्च निमित्तकारणत्वम् अभिन्ननिमित्तोपादानत्वं च प्रतिपादयति इति च दर्शयति। अन्यथा नारायणः जगन्मूर्तिः इत्येवं रूपेण प्रत्युत्तरं नायाति।
स एव एवम् अवस्थितः इत्येवं रूपेण उपपादनमपि नायाति। सः सनातनः इति च वदन् अनेन प्रत्युत्तरेण पितामहस्य प्रत्युत्तरेण तुष्टाः ऋषयः। यतो हि ऋषयः जगत् सृष्टिस्थितिकर्तारं कम् इति अवगन्तुं पितामहस्य सन्निधिं येत्य प्रश्नमकुर्वन् तत्प्रश्नस्य प्रत्युत्तररूपेण च अयं पितामहः स्पष्टम् उपपादनम् अकरोत्। तदानीं तेऽपि ऋषयः पितरो देवा महाभूतानि धातवः जगन्मूर्तिः इत्युक्तं खलु। तर्हि जगति वयं सर्वेपि स्मः। समेषाञ्च सर्वेषां स एव सनातनः। कारणं किम्? अस्मत्पितृपितामहः प्रपितामहादयः अस्मत्कारणभूताः नैव भवितुमर्हन्ति वा इत्येवं रूपेण तन्मुखगत आशंकादिकञ्च आलोक्य ऋषिमुखगत आशंकादिकञ्च आलोक्य सः पितामहः एव तत्प्रत्युत्तरस्य पुनः अनुवर्तनं करोति। हे ऋषयः, भवन्तः सर्वेपि ये परञ्च पितरः पितृपितामहः प्रपितामहादयः सर्वेपि ये च परं ब्रह्म रुद्र इन्द्रादयः देवाः कुबेरादयः देवाः एते सर्वेपि एवञ्च यच्च पाञ्चभौतिकं निखिलम् अत्र परिदृश्यमानं वर्तते पृथिव्यप्तेजो वायुवाकाशरूपेण च यानि भूतानि वर्तन्ते ये च धातवः नाम यस्य कस्यापि कार्यस्य कारणरूपेण विद्यमान मूलस्वरूपरूपेण भवन्ति ते सर्वेपि न केवलं तावदेव जङ्गमाजङ्गमञ्च इदम् अतिशयेण गच्छति यत् च न गच्छति चलनादिकमपि नास्ति अजङ्गमम् नाम स्थावरं जङ्गमञ्च। पशुः प्राणिविशेषः कीटादयः पक्षिणः मनुष्याः एवञ्च पर्वतमहीधरादिकं तरुगुल्मादिकम् एतेषाञ्च सर्वेषाञ्च कारणं तत् परं ब्रह्मैव। अतः स्पष्टयति इदमः प्रत्यक्षगतं प्रत्यक्षतः यत् वयं साक्षात् पश्यन्तः स्मः घटपटादिकं च निखिलम् अस्मत्परितः विद्यमानं निखिलमपि जगत् नारायणोद्भवम् एतस्मात् नारायणात् एव समुत्पन्नम् इति च स्पष्टयति सः पितामहः। न केवलं तावदेव प्राच्य उदीच्य दाक्षिणात्य पाश्चात्य सर्वशिष्टैः सर्वधर्म सर्वतत्त्वव्यवस्थायाम् इदमेव पर्याप्तम् इति परिगृहीतं यत् वैष्णवं पुराणं वर्तते। विष्णुपुराणं सर्वेषां पुराणानां मध्ये विष्णुपुराणस्य पारम्यम् अनितरसाधारणम्। तं विष्णुपुराणं तु सर्वेपि अङ्गीकुर्वन्ति। तदपि अविगीतरूपेण कुत्रापि विरुद्धा गीतिः उपपादनमेव न भवति। विष्णुपुराणं वयं नाङ्गीकुर्मः इति तु न कदापि एकमपि वाक्यम् एतद्विषये नायाति। पुराणानां मध्येपि इदमेकं पुराणं पर्याप्तम्
इत्येव उपपादयन्ति। इदमेकमलम् अनेनैव सर्वमपि उपपादितं भवति इत्येवं रूपेण स्वीकुर्वन्ति सर्वेपि। के सर्वेपि स्वीकुर्वन्ति? किमर्थम् अङ्गीकुर्वन्ति? सर्वेपि स्वस्वधर्मव्यवस्थायामपि इदं विष्णुपुराणमेव प्रमाणरूपेण उपादाय उपपादयन्ति। विष्णुपुराणे यस्य कस्यापि धर्मस्य धर्मविशेषस्य च उपपादनमागतं चेत् तेन ते अत्यन्तं तुष्टाः भवन्ति, यतोहि विष्णुपुराणे एव आगतम्। अतः सर्वधर्मव्यवस्थायां सर्वतत्त्वव्यवस्थायामपि इदमेकमेव पुराणं पर्याप्तम् इत्येवं रूपेण अन्यपुराणापेक्षया एतत् पुराणविषये अविगीतत्वेन रूपेण स्वीकृतिः सर्वेषां वर्तते, सार्वकालिकरूपेण वर्तते, सर्वतत्त्वव्यवस्थायां वर्तते, सर्वधर्मव्यवस्थायामपि एतस्य एकस्यैव पुराणस्य स्फुटरूपेण स्वीकृतिः वर्तते। के स्वीकुर्वन्ति? सर्वेपि। प्राच्याः, दाक्षिणात्याः, उदीच्याः, पाश्चात्याः अपि। लोके रत्नत्रयं प्रसिद्धं, तन्मध्ये प्रथमं रत्नम् इति चेत् पुराणरत्नम्। पुराणरत्नरूपेण च विष्णुपुराणस्यैव स्वीकृतिः। तत् सर्वे अङ्गीकुर्वन्ति। भारते वर्षे ये परं प्राच्याः उदीच्याः, नाम प्राच्यां दिशि विद्यमानाः, उदीच्यां दिशि विद्यमानाः, दक्षिणस्यां दिशि विद्यमानाः, उत्तरस्याम् अर्वाग्दिशि च विद्यमानाः, पाश्चात्याः अपि पश्चिमदेशीयाः अपि, भारतवर्षात् बहिर्विद्यमानाः अपि अन्ये सर्वेपि तत्त्वविदः एतं विष्णुपुराणम् अविगीतरूपेण इदमेकमेव पर्याप्तम् इत्यङ्गीकुर्वन्ति। सर्वेपि शिष्टाः तत्त्वविदः एतस्य स्वीकृतिं कुर्वन्ति। तत्तादृशपुराणरत्ने उपपाद्यते। अतः तद्वदति वैष्णवं पुराणमपि जन्माद्यस्य यतः इति जगज्जन्मादिकारणं ब्रह्मेत्यवगम्यते। जगज्जन्मादिकारणं किमिति प्रश्नपूर्वकं विष्णोः सकाशादुद्भूतम् इत्यादिना ब्रह्मस्वरूपविशेषप्रतिपादनैकपरतया प्रवृत्तमिति सर्वसम्मतम्। यज्जन्माद्यस्य यतः इति सूत्रमागतम्। सूत्रञ्च श्रुतेः अर्थानुसन्धानं कृत्वा तत्र ब्रह्मैव जगत्कारणम् इत्येवं रूपेण उपपादयति इति च निर्धार्य प्रतिपादितम्। तत्प्रश्नस्य प्रत्युत्तररूपेण विष्णुपुराणे अपि तद्ब्रह्मा इत्येवं रूपेण यथा उपनिषदि उपपादितं प्रत्युत्तरं यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व अनन्तरं तद्ब्रह्म इत्युक्तम्। तद्ब्रह्म किम्? कस्मादिदं निखिलमपि उत्पन्न यस्मादिदं निखिलमपि उत्पन्नम् इति चेत् तदानीं वक्ति तद्ब्रह्म इत्युक्तं खलु, तद्ब्रह्म विष्णुः। अतः वक्ति विष्णोः सकाशादुद्भूतम्, यः सर्वत्र सम्पूर्णरूपेण अन्तः बहिः सर्वत्रापि व्याप्य अवस्थितः विष्णुः नारायणः, तस्मादेव इदं प्रत्यक्षतः परिदृश्यमानं निखिलं जगत् समुत्पन्नम् उद्भूतम् इत्यादिना
ब्रह्मस्वरूप प्रतिपादनैकपरतया ब्रह्मस्वरूपं किमिति चेत् सृष्टिस्थितिलयकारणमेव ब्रह्म इति तत् ब्रह्मस्वरूप प्रतिपादनार्थमेव इदं विष्णुपुराणं प्रवृत्तम् इत्यपि एते सर्वेपि अङ्गीकुर्वन्ति तत्त्वविदः। तथा तत्रैव प्रोक्तं विष्णुपुराणे एव किमिति प्रकृतिर्या मयाख्याता व्यक्ताव्यक्तस्वरूपिणी पुरुषश्चाप्युभावेतौ लीयेते परमात्मनि। लोके यत् परिदृश्यते एषा प्रकृतिः अत्रैव ये परं परिदृश्यन्ते एते पुरुषाः जीवाः ते सर्वेपि परमात्मनि लीयन्ते। या प्रकृतिः वर्तते तस्य स्वरूपं किमिति चेत् सा कदाचित् अव्यक्तरूपेण भवति कदाचित् व्यक्तरूपेण भवति। अतः सा प्रकृतिः व्यक्ताव्यक्तस्वरूपिणी माया खलु। व्यक्ताव्यक्तस्वरूपिणी सा माया यया मायया बद्धः अयं पुरुषः जीवः तौ उभौ अपि परमपुरुषे एव लीनाः लीनौ भवतः। मया इति अस्ति मया आख्याता या प्रकृतिः मया आख्याता सा इत्यर्थः। आख्याता आसमन्तात् प्रोक्ता प्रकृतिः एषा मया एव खलु उक्ता। या उक्ता प्रकृतिः माया इत्यादिना सा प्रकृतिः व्यक्ताव्यक्तस्वरूपिणी एवञ्च एषः पुरुषः उभौ अपि परमात्मनि लीयेते लयं प्राप्नुतः। तस्मादेव उत्पन्नाः अतः तस्मिन्नेव लयं प्राप्नुवन्ति इमे। नाम जगदेव सम्पूर्णं चिदचिदात्मकम् अतः तत् चिदचित्स्वरूपं जगत् कार्यस्वरूपं जगत् कारणे लयं प्राप्नोति लीनं भवति इति तदेव विष्णुपुराणम् उपपादयति। सर्ववेद वेदान्तेषु सर्वैः शब्दैः परमकारणतया अयमेव गीयते इत्यर्थः। परमात्मा च सर्वेषाम् आधारः परमेश्वरः। एतेषां सर्वेषां चिदचिद्रूपेण विद्यमानानाम् आधारः परमपुरुषः। सः कः? यः वेद वेदान्तेषु च वेदेषु वेदान्तेषु च निखिलेषु वेदेषु विशेषतः वेदस्य अन्तभागे उपनिषत्सु च विष्णुनामा गीयते। विष्णुः नारायणः विष्णुः इत्येवं रूपेण प्रतिपाद्यमानः भवति। सः परमेश्वरः परमात्मा एव एतेषां सर्वेषां च प्रकृतितत्त्वरूपेण विद्यमानानां च सर्वेषां पुरुषतत्त्वरूपेण विद्यमानानां च सर्वेषां नाम सम्पूर्णस्य जगतः कारणम् इत्यर्थः। आधारः इत्यर्थः। योऽयम् आधारः स एव कारणरूपेण भवति। तस्मिन्नेव लीयते इति चेत् प्रकृतिरपि लीयते पुरुषोऽपि लीयते। लयावस्थायां कारणावस्थायां तदीयं नाम रूप उभयमपि तस्मिन् लीनं भवति। प्रख्यापन अर्हं न भवति। अतः
नामरूप विभाग अनर्हावस्थायां कारणे लीनं भवति तिष्ठति कार्यावस्थायां नामरूप विभाग अर्हावस्थां प्राप्य विस्तारं प्राप्नोति सर्वेषु वेदान्तेषु सर्वत्र च सर्वैः अपि शब्दैः अयमेव विष्णुनारायणादि भिन्न भिन्नैः शब्दैः परमकारणतया आकाश प्राणादि शब्दैरपि परमकारणतया अयमेव वेद वेदान्तेषु गीयते यथा सर्वासु श्रुतिषु केवल परब्रह्म स्वरूप विशेष प्रतिपादनायैव प्रवृत्तो नारायणानुवाकः यथा नारायणानुवाकः प्रवृत्तः श्रुतिषु तथा सर्वेषु पुराणेषु नारायण अनुवाकवत् केवल परब्रह्म स्वरूप प्रतिपादनार्थमेव इदं विष्णुपुराणं प्रवृत्तम् अतः एतस्य विष्णुपुराणस्य तावन्माहात्म्यं नारायण शिखोपनिषद्वत् अस्य स्थानम् अतः नारायणानुवाकः यथा प्रवृत्तः तथा वैष्णवञ्च इदं पुराणं परमपुरुषस्य नारायणस्यैव परत्वं प्रतिपादयितुं प्रवृत्तम् अतः वदति ऋषयः अपि पृच्छन्ति तं पितामहं सोऽहमिच्छामि धर्मज्ञ श्रोतुं त्वत्तो यथा जगत् बभूव भूयश्च यथा महाभाग भविष्यति इच्छामि अहं हे धर्मज्ञ त्वत्तः अहं श्रोतुमिच्छामि धर्मं जानाति इति धर्मज्ञः पूर्णरूपेण प्रत्येकस्य वस्तुतत्त्वस्य को धर्मः इति त्वमेव जानासि अतः त्वत्तः एव वयम् एतत् ज्ञातुम् इच्छामः इदं जगत् कथम् अभवत् कस्माद् अभवत् भूयश्च अग्रे वारं वारं कथं भविष्यति अग्रे च लयावस्थायां कथं तिष्ठति इत्यादिकं तु वयं त्वत्तः एव सम्यक् श्रुत्वा अवगन्तुम् इच्छामः अहमिच्छामि इति ऋषिः पृच्छति यन्मयं च जगद्ब्रह्मन् यतश्च तच्चराचरम् इदं निखिलं जगत् यन्मयम् वयं वदामः खलु ब्रह्ममयम् इति केन इदं निखिलं जगत् व्याप्तं वर्तते यतः एतत् यस्मात् कारणात् एतत् चराचरात्मकं जगत् उद्भूतं भवति उत्पन्नं भवति अन्ते च नाशावस्थायां यं लीनं प्राप्नोति कं लीनं प्राप्नोति इत्यर्थः यथा लीनम् अभवत् यत्र लयमेष्यति पूर्वं लीनमासीत् तत् कथमागतम् यतः लयं च प्राप्नोति यस्मिंश्च लयं प्राप्नोति यत्र लयमेष्यति तत्सर्वमपि वयं त्वत्तः एव श्रुत्वा अवगन्तुम् इच्छामः तत्परं ब्रह्म किम् इति अस्मत्कृते उपपादय इत्यभिप्रायः इति प्रक्रम्य विष्णोः सकाशात् उद्भूतं जगत् तत्रैव च स्थितम् पुनर्पणि संकल्पना आरंभिंचुडूंगा मतलब पुण्याह
विष्णोः सकाशादुद्भूतं जगत् तत्रैव च स्थितम् विष्णोः नारायणस्य सकाशात् उत्तरम् सर्वं तस्मादेव उत्पन्नं भोः तत्रैव स्थितं नाम तस्मिन् नारायणे एव स्थितं नाम तदधीने एव तिष्ठति तदधीने एव रक्षितं भवति इत्यर्थः स्थितिः एवञ्च नियमनम् एतयोः द्वयोः अपि कर्ता नियमनकर्ता सः विष्णुः नारायणः एव यतः अस्य जगतः स्थितिः लयः इत्यादिकं भवति सः विष्णुः नारायणः सः पराणामपि परः पराणामपि परः सन् परमः वर्तते एवं यद्यत् अत्र परिदृश्यमानं वर्तते तन्निखिलमपि परमात्मात्मसंस्थितः अयमात्मा परमात्मनि संस्थितः सम्यक् तत्रैव विद्यमानः यतोहि तस्मादेव उत्पन्नो भवति तस्मादेव रक्षितो भवति तस्मिन्नेव लीनो भवति अतः परमात्मात्मसंस्थितः अयं प्रपञ्चः सम्पूर्णः प्रपञ्चः उत्पत्तेः पूर्वम् उत्पत्ति अवस्थायां स्थित्यवस्थायां एवञ्च अन्ते लयावस्थायां लयानन्तरमपि पुनः उत्पत्त्यवस्था यावता न प्राप्यते तदानीमपि तावत्पर्यन्तमपि इत्थञ्च सार्वकालिकरूपेण तस्मिन्नेव परमपुरुषे अयं प्रपञ्चः स्थितः अतः परमात्मात्मसंस्थितः परमात्मानमेव परमपुरुषमेव आत्मरूपेण उपादाय अयं प्रपञ्चः सम्यक् स्थितः सम्यक् इत्यनेन सर्वावस्थास्वपि स्थितः इत्यभिप्रायेण उच्यते रूप वर्णादि निर्देश विशेषण विवर्जितः अयं परमपुरुषः परमात्मा कीदृशः इति चेत् सः विशेषेण वर्जितः येन केनापि यस्य कस्यापि अधीने विद्यमानः नास्ति यथा घटपटादिकं किमपि तस्मिन् रूपं वर्तते चेदेव अस्मत्कृते गोचरीभूतं भवति अवगतं भवति स्थितिर्भवति तत् मृत्तिकादि संवलितं भवति चेदेव स्थितं भवति तत् औष्ण्यादिना पाकादिकं कृतं चेदेव मृत्तिका विशेषः जलधारण अर्हः भवति एवं सर्वम् अन्य नियन्त्रितं भवति अयं परमपुरुषः यस्य कस्यापि नियन्त्रणे नास्ति रूपाधीनः अपि नास्ति रूप अनधीनः अपि नास्ति रूपमपि स्वाधीने संस्थाप्य रूप अनधीनः सः आकारमपि स्वाधीने संस्थाप्य आकार अनधीनः अयम् इदम् एतदेव रूपम् इति तस्य नास्ति अयम् एष एव आकारः इति परमपुरुषस्य कृते नास्ति अत एव परमपुरुषः कदाचित् मत्स्यरूपेण कदाचित् कूर्मरूपेण कदाचित् चित्रविचित्र नृसिंहादिरूपेण अन्यान्यस्वरूपेण समागच्छति इदम् एतत् एतावत् इत्थमेव तस्य रूपं दिव्यमङ्गलविग्रहादिकम् इति नास्ति जगद्रूपेणापि भवति जगद्रूपादिकं विहाय अणु परमाणु अणोरणीयान् तत्तादृशरूपेणापि भवति साकार निराकारः अपि
निराकार रूप आकारेणापि स एव अवस्थितः भवति। इदम् इत्थम् एतदेव आकारः इति तत्कृते नास्ति। अतः स्पष्टयति रूपवर्णादि निर्देश विशेषण विवर्जितः। एतदेव विशेषणं तस्य इति नास्ति। अखिल हेय प्रत्यनीकः समस्त कल्याण गुणाकरः इत्येवं रूपेण वयम् उभयलिंग विशिष्ट रूपेण तं परमात्मानं वदामः। लिंगरूपेणापि भवति अलिंगरूपेणापि भवति। उभयलिंगी अपि सः अनुभयलिंगी अपि सः। एतदेव विशेषणम् एवमेव इति नास्ति। समस्त कल्याण गुणाकरोऽपि विशेषणरहित रूप विशेषणेनापि सह अवस्थितः भवति। अतः विशेषण विवर्जितः अपक्षय विनाशाभ्यां परिणामार्धि जन्मभिः विवर्जितः। तत्रान्वयः क्षयोऽपि नास्ति, विनाशोऽपि नास्ति, परिणामः अपि नास्ति, वृद्धिरपि नास्ति, लयोऽपि नास्ति, लीनतापि नास्ति, क्षीणतापि नास्ति। तस्य परमपुरुषस्य कृते परिणामो यद्यपि परमपुरुषः एव जगद्रूपेण परिणामं प्राप्नोति, परन्तु परमपुरुषस्वरूपे कोऽपि परिणामः न भवति। तद्विशेषणभूत जीवे तद्विशेषणभूत प्रकृतौ एव परिणामः। अतः वृद्धिक्षयादिकं निखिलमपि तच्छरीरे चेतनाचेतनेष्वेव चेतनाचेतने एव तस्मिन् तु न किमपि विकारादिकम्। अतः वदति परिणाम वृद्धि जन्मभिः अयं वर्जितः इति वक्तुं शक्यते। किमिति वक्तुं शक्यते? केवलम् अस्ति इति वक्तुं शक्यते। इदं परं ब्रह्म किम् इति चेत् अस्ति, आसीत्, सत् इत्येव वक्तुं शक्यते। वर्तते, परन्तु इदमित्थम् एतदेव स्वरूपम् एतदेव विशेषण विशिष्टम् एवमेव इत्येवं रूपेण न। सर्वत्रासु समस्तं च वसत्यत्रेति वै यतः। अतः अयं परमपुरुषः सच्छब्दवाच्यः वासुदेव शब्दवाच्यः निखिलं जगत् स्वाधीने वर्तते, परन्तु एषः एतदेव रूपेण वर्तते इति वक्तुं न शक्यते। विश्वरूपः अपि स एव विश्वस्वरूपरूपेणैव सर्वत्रापि वर्तते इत्येवं रूपेणापि वक्तुं शक्यः नास्ति। अतः अयं वसति, सर्वं स्वस्मिन् अधिवासयति, सर्वं स्वाधीने स्थापयति। अतः वासुदेव शब्दवाच्यः अयम्। अत एव विद्वद्भिः एवं परिपठ्यते। तदेव परमं ब्रह्म नित्यम् अजम् एतत् व्ययरहितम् अव्ययम् एकस्वरूपं सर्वदा प्रकाशस्वरूपं तडिदिव विद्युदिव विद्यमानं हेयाभावाच्च निर्मलम्। हेयभाव हेयाभावात् हेयस्य अभावात् दोषस्य अभावात् इदं मलरहितं निर्गतं मलं यस्मात् तत् निर्मलं परं ब्रह्म। तदेव सर्वमेतत् व्यक्ताव्यक्तस्वरूपवत्। अतः इदं परं ब्रह्म कुत्रचित् व्यक्तरूपेण अवगतं भवति, कुत्रचित् व्यक्तरूपेण स्वस्वरूपं न प्रदर्शयत्येव। अतः इदम् अव्यक्तरूपेणापि भवति, व्यक्तरूपेणापि भवति। जगद्रूपेण व्यक्तः परमपुरुषः, कारणरूपेण सद्रूपेण परमकारणरूपेण अव्यक्तः। अव्यक्तरूपा प्रकृतिः अपि परमपुरुषः, व्यक्तरूपम् इदं जगदपि परमपुरुषस्वरूपमेव। अतः व्यक्ताव्यक्तस्वरूपवत्। इदमेव अस्य परमपुरुषस्य अघटितघटना सामर्थ्यम्। इदं कथं भवितुमर्हति इति चेत् तत् परे ब्रह्मणि परमात्मनि परमपुरुषे एकस्मिन्नेव भवितुं शक्यम्। अतः एव तत् सर्वकारणकारणम्।
तथा पुरुषरूपेण कालरूपेण च स्थितम् पुरुषरूपेण जीवरूपेण विराट स्वरूपेण अन्यान्य स्वरूपेणापि स्थितः कालरूपेणापि स एव वर्तते सः काल अधीनः नास्ति परन्तु कालः तदधीनः सः कालरूपेण वर्तते अतः महाकालः स एव सः सर्वभूतप्रकृतिं विकारान् गुणादिदोषांश्च मुने व्यतीतः हे मुने सः परमपुरुषः विकारात् व्यतीतः विशेषेण अतीतः गुणैरपि अतीतः गुणातीतः सः यत्परं सत्वं रजः तमः इत्येवं रूपेण जगति तद् प्रकृतौ वयं गुणम् आलोकयामः तैः गुणैः अयमतीतः यद्यपि समस्तकल्याणगुणाकरः परन्तु प्राकृतिकगुणैः येभिः अयम् अतीतः अतः सर्वावरणः अखिलात्मा तेनास्कृतं यद्भुवनान्तराले अतीत सर्वावरणः अयं परमपुरुषः सर्वैः अपि आवरणैः अतीतः सत्त्वावरणेन रजोवरणेन तमोवरणेन च अतीतः अतः त्रिगुणातीतः अयम् आवरणैरतीतः अतः सत्त्वः अपि नायं शुद्धसत्त्वः सर्वेषामपि सत्त्वरजस्तमोरूपगुणानामपि अयमात्मा परन्तु तैः गुणैः अयं न विशिष्टः तेन इदं निखिलमपि भुवने विद्यमानं निखिलमपि अन्तराले निगूह्य विद्यमानमपि निखिलं तेनैव व्याप्तं तेनैव आस्कृतम् आसमन्तात् ततं व्याप्तम् अतः अयं समस्तकल्याणगुणात्मकः गुणैः अतीतः निखिलैः गुणैः अपि विशिष्टः स्वशक्तिलेशोद्धृतभूतवर्गः एतस्य जगतः सृष्ट्यर्थं सः स्वकीयां सम्पूर्णां शक्तिं स्वकीयं सम्पूर्णं सत्त्वं पूर्णरूपेण व्ययीकृत्य सृष्टवान् इत्यपि न वयं कदाचित् एकां कंपनीं वा एकं केन्द्रं वा किमपि स्थापयामः तदानीम् आस्माकीनं निखिलमपि तस्मिन् समर्प्य कुर्मः तदानीम् एकं केन्द्रं समुद्घाटितं भवेत् एकं गृहं निर्मितं भवेत् एकः परिवारः सज्जो भवेत् परन्तु परमपुरुषस्य कृते स्वकीयस्य केवलस्य अंशस्य योगेनैव इदं निखिलं जगत् सृष्टं भवति स्वकीय संपूर्ण शक्तेः प्रयोगः नापेक्षितः यतोहि इदं जगत् एकपाद्विभूतिः यतोहि अयं त्रिपाद्विभूतेः अपि नायकः स्वशक्तिलेशेनैव समुत्पादयति स्व अंशलेशेनैव जगदुत्पादयति केवलम् एकं जगत् न अंडकोटि ब्रह्माण्डस्यापि सर्जनं करोति तदपि लीलया करोति जल बुद्बुदवत् सृष्टिलयादि जगत् सृष्टिस्थितिलयादिकं करोति अनायासेन करोति एवं रूपेण जगद्रूपेण सः स्वरूपम् उपादाय क्लेशमनुभवति वा इति चेत् न यतोहि इच्छया एव अयम् एवं रूपेण जगद्रूपेण अवस्थितो भवति अस्मदादिरूपेणापि अवस्थितो भवति स्पष्टयति इच्छागृहीत अभिमत ऊरुदेहः रामकृष्णादिरूपेणापि सः स्वरूपम् अवाप्य मत्स्यकूर्मादिरूपेणापि स्वरूपम् अवाप्य यथा अस्माकम् ऊरुः मांसादिकं
पादादिकं भवति तथा सः ऊरुदेहादिकम् अवाप्य अस्मत्पुरतः समागच्छति स्वेच्छया एव। अस्माभिः कदाचित् अस्माकं स्वरूपादिकम् प्राप्तव्यं चेत् अस्माभिः महान् प्रयासः कार्यः। अस्मत् पितृपितामह प्रपितामहादयः अपि अस्मत्परिवारजनाः अपि महत् प्रयासादिकं कुर्वन्ति, तदानीमेव वयं सिद्धाः भवामः। अतः अस्मदादिस्वरूपादिषु प्रयासः अत्यधिकः परमपुरुषस्य कृते एव नास्ति। इच्छति चेत् झटिति तत्तादृशस्वरूपादिकं भवति। एवम् अस्माकं पूर्वकर्माद्यनुगुणमेव वयम् एतादृशं शरीरादिकं प्राप्नुमः। परमपुरुषस्य कृते एव नास्ति। कर्मबद्धदेहः नास्ति, इच्छागृहीतशरीरम्। संसाधित अशेषजगद्धितोऽसौ। सम्पूर्णस्य जगतः हितम् असौ सम्यक् साधयति। तेजो बलैश्वर्य महावबोध सुवीर्य शक्त्यादि गुणैकराशिः सः भगवान्। तेजः बलम् ऐश्वर्यं महावबोधः ज्ञानं वीर्यं शक्तिः इत्यादि षड्गुणाः ये वर्तन्ते तैः गुणैः अयं युक्तः। एतेषां सर्वेषां गुणानाम् एकराशिः इति चेत् एषः परमपुरुषः। गुणानामेव एषः एकः मूर्तिरूपेण विद्यमानः। एकत्रैव एते सर्वेऽपि गुणाः राशिवद् वर्तन्ते, पूर्णरूपेण विलसन्ति, प्रकाशमानाः वर्तन्ते। अतः अयं पराणामपि परः। सकलाः क्लेशादयः यत्र न सन्ति परावरेशे तादृशः अयं परमहापरः। क्लेशादयः यस्मिन् परावरे न सन्ति, ईषदपि नास्ति। सः अयम् ईश्वरः प्रकटस्वरूपः व्यष्टिरूपेणापि वर्तते, समष्टिरूपेणापि वर्तते, व्यक्तरूपेणापि वर्तते, अव्यक्तरूपेणापि वर्तते। व्यष्टिरूपेण संघटितत्वेन रूपेण एकस्वरूपेणापि भवति, समष्टिरूपेणापि भवति, व्यष्टिरूपेणापि भवति, विस्तृतरूपेणापि भवति। सर्वेषामपि दर्शनकर्ता, सर्वेषामपि वेत्ता, सर्वं जानाति, सर्वं पश्यति, सर्वशक्तः अपि अयमेव। अतएव अयं परमः ईश्वरः। अन्ये तु ईश्वराः राजानः, एषः तु परमेश्वरः। संज्ञायते येन ततस्तदो अदोषं शुद्धं परं निर्मलमेकरूपम्। अदोषम् इदं शुद्धं परं स्वरूपं सम्यक् ज्ञायते। दोषरहितमिदमिति। दोषस्य ईषदंशो भवति चेदपि एतादृश जगत्कारणत्वं न हि भवितुमर्हति। पश्यन्तु, लोकेऽपि सामान्यसृष्ट्यादावपि परत्वम् अपेक्षितं, शुद्धिः अपेक्षिता। परमपुरुषः सम्पूर्ण जगन्निर्माणकर्ता, जगन्निर्माति, स्वस्मादेव स्वयमेव जगद्रूपेण भवति। तर्हि तत् कारणस्वरूपं कियत् शुद्धं भवेत्, परमं शुद्धम्। एकस्यापि मलस्य ईषदपि सम्बन्धः न भवेत्। सम्यक् सन्दृश्यते वाप्यधिगम्यते वा तज्ज्ञानमज्ञानमतोऽन्यदुक्तम्। तत् ज्ञानं
अज्ञानतः अपि अन्यत् एतत् सम्यक् दृश्यते इत्युच्यते, सम्यक् ज्ञायते इत्यपि उच्यते। तत्तादृशरूपेण विद्यमानमिदं ज्ञानस्वरूपं परं ब्रह्मस्वरूपं तत् सर्वतः अपि अन्यत् भिन्नम् इत्युक्तम्। इदं सर्वमेव तत् न, येभिः सर्वैरपि तत् अन्यत्। अतः चेतनाचेतन व्यतिरिक्तस्वरूपं तत् परं ब्रह्म। चेतनाचेतनस्वरूपेणापि वर्तते, परन्तु तेभ्यः भिन्नमपि वर्तते। इति परब्रह्मस्वरूपं विशेष निर्णयाय एव प्रवृत्तम्। अन्यानि सर्वाणि पुराणानि अन्यपराण्येतदेव। अतः तत् परब्रह्मस्वरूप निर्णयाय एव इदं विष्णुपुराणं प्रवृत्तम्। अतः एतत् पुराणरत्नं। तदुक्त अर्थानुसन्धानं पश्यामः चेत् स्पष्टरूपेण नारायणस्यैव परत्वम् इति सिद्धं भवति। कुत्रचित् अन्यपुराणेषु वर्तते खलु इति चेत् अन्यानि पुराणानि अन्यान्यपुराणानि एतदविरोधेनैव ज्ञेयानि नेयानि च। कुत्रचित् नेतुमपि न शक्यते, ज्ञातुमपि न शक्यते इति चेत् तत् अनादरणीयम्। अन्यपरत्वञ्च तत्तदारम्भप्रकारैः अवगम्यते। अन्यपरत्वं वर्तते खलु इति चेत् तत्तत्पुराणस्य आरम्भादिकं पश्यामः चेत् तेनैव एतत् सर्वमपि स्फुटं भवति। परन्तु विष्णुपुराणे आरम्भादन्तपर्यन्तमपि विष्णुपारम्यप्रतिपादनं नारायणपारम्यप्रतिपादनं स्फुटम् अवगम्यते। यत्र क्वापि नयनमपि कर्तुं न शक्यते, तदविरोधेन उपपादयितुं न शक्यते, तर्हि तत् अनादरणीयम्। सर्वात्मना विरुद्धांशाः यत् तामसत्वात् अनादरणीयः। कारणं तत् तमोगुणसम्बन्धोऽस्ति, अतः एवं रूपेण तत्सर्वमपि तत्र आगतमिति कृत्वा तत् अनादरणीयम्। यद्यपि पुराणादिकं निखिलमपि परमप्रमाणमेव, परन्तु विष्णुपुराण अविरोधि एव ग्राह्यं। तद्विरोधि किमपि भवति चेत् तत्सर्वमपि अनादरणीयं। नाम नारायणपारम्य अविरुद्धं यद्यद्वर्तते तत्सर्वमपि ग्राह्यं, तद्भिन्नं निखिलमपि अस्माभिः यथा कथमपि नेयं, नेतुमपि न शक्यते, तर्हि अनादरणीयम्। एकमपि तत्त्वं तुच्छं तु न भवत्येव। सर्वमपि नारायणपरत्वप्रतिपादनार्थमेव अन्यपरत्वमपि प्रतिपादितम् इत्येवं रूपेण नेयम्। अन्यपरत्वप्रतिपादने एव खलु एतत्परत्वं मिथ्याकारकमपि ख्यापितं भवति। तदर्थमुक्तम् इति दृष्ट्या वा उपपादनीयं। तदानीं सर्वे शब्दाः नारायणस्यैव वाचकाः, परमात्मनः एव वाचकाः इत्यादि अपि सम्यक् सुसाधितमपि भवति इति इतिहासपुराणैरपि श्रीमन्नारायणस्यैव परत्वं सिद्धं भवति इत्यभिप्रायः एतस्मिन् घट्टे स्फुटरूपेण प्रतिपादितः। तदग्रे अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः। यथा सौकर्यं पारायणं कुर्वन्तु। अहं तु अग्रे किमपि कार्यार्थं गमिष्यामि।